धीरात्वास्य महिनाजनूं शिवियस्तस्तं भरोदसी चिदुर्वीः प्रनागमृष्वन्नुदे बृहन्तं द्विता नक्षत्रं वप्रथ च भूमा उत स्वया तन्वासंवदेत् कदान्वान्तर्परुणे भुवानी किं मे हव्यमहृणानोजुषेत कदा मृळीकं सुमना अभिख्यं पृच्छेतदेनो वरुणदिदृक्षूपो एमि चिकितुषो विपृच्छम् समानमिन्मे कवयश्चिदाहुरयं हतुभ्यं वरुणो गृणीते किमाग आस वरुणज्येष्ठं यल्स्तोतारञ्जिघांससि सखायं प्रतन्मे वोचो दूलभस्वधावो वत्वानेना नमसा तुरा इयाम् अवद्रुग्धानि पित्र्या सृजानो वया वयं चक्रमातनूभिः अवराजिन्वशुतृपन्नतायुं सृजा वत्सन्नदां नो वसिष्ठं न सस्वो दक्षो वरुणधृतिः सा सुरामन्युर्विभीदको अचित्तिः अस्तिद्यायान्गनीयस उपारे स्वप्नश्चनेदनृतस्य प्रयोता अरन्दासो न मीलुषेकरान्यहं देवाय भूर्णये नागा अचेत यदचितो देवो आर्यो गृत्संराये कवितरो जुनातिः अयं सुतोभ्यं वरुणस्वधावो हृदि स्तोमा उपश्रितश्चिदस्तु शन्नाः क्षेमे समुयोगेनो अस्तु यूयं वात स्वस्तिभिः सदा नः।